Nityanandam, Kailasa welcomes you all to the Nityotsava celebrations. Puja is where we mirror our brains with the powerful neurological activity of the supreme pontiff of Hinduism, Bhagavan Shri Nityananda Paramashivam, who is the ultimate manifestation of Paramashiva. Here, in this auspicious moment of space time, through this puja, we will access the higher vertical time zones. Let us now offer our heartfelt gratitude and devotion to the supreme pontiff of Hinduism and all his deities in Kailasas around the world. ॐ सहस्रदलपङ्कजे सकलशीतरश्मिप्रभं वराभयकराम्बुजं विमलगन्धपुष्पाम्बरं प्रसन्नवदने क्षणं सकलदेवतारूपिणं स्मरेत् शिरसि हंसकं तदभिधानपूर्वं कुर्वम् अथ धूपः ॐ धूरसि धूर्वधूर्वन्तं धूर्वतयोऽस्मान् धूर्वदितं धूर्वयं वयं धूर्वामस्त्वं देवानामसि संस्थितमं वप्रतमं ज्येष्ठतमं मन्यतमं देवहूतममृतमसि हविर्दानं त्रिगुंहस्वमाह्वाः मित्रस्य त्वा चक्षुषा प्रेक्ष्येर्मा संविक्ता मात्वाहिकं शिशुम् श्रीसर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः धूपमाग्रापयामि अथ दीपः ॐ उद्दीप्य स्वजातवेदो भग्निं निरृतिं मम पशुभृत्यमग्यमावह जीवनं च दिशो दिशा मानोहिकं श्रीर्जातवेदो रामश्वं पुरुषं जगत् अभिद्रदग्नागहि श्रिया मा परिपादया श्रीसर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः दीपं सन्दर्शयामि अथ नैवेद्यम् ॐ मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीन सन्तोषति मधुरक्तमुदोषसि मधुमत्पार्थिवपुङ्गजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुभागं अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधु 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 श्रीसर्वदेवदेवी स्वरूपाय भगवते श्रीनित्यानन्दपरमशिवाय नमः नैवेद्यं निवेदयामि नैवेद्यानन्तरमाचमनं समर्पयामि नीराजनम् ॐ साङ्ग्रहण्येष्ट्यायतते इमां जनतागुं सङ्ग्रहाणीति द्वादशारत्नीरजना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुद्धे मौञ्जी भवति पूर्वैमुञ्जाः पूर्वैर्मुञ्जाः
अदृशावताराय ज्योतिस्तम्भस्वरूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम् तत्त्वज्ञानप्रदाताय नित्यानन्देश्वररूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम् मूलप्रकृतिरूपाय परमशिवशक्तिस्वरूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम् दण्डत्रिशूलहस्ताय कालकालस्वरूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम् आदिपूज्याय देवाय सकृत्पूर्णत्वरूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम् सर्वाभयविनाशकाय शत्रुसंहाररूपिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम् योगपट्टाभिषिक्ताय राजसन्न्यासधारिणे श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम् सार्वभौमैकपत्याय राजराजार्चिताय च श्रीकैलासप्रधानाय नित्यानन्दाय मङ्गलम् मङ्गलम् कल्पवृक्षाय मङ्गलम् ज्ञानदायिने परमशिवाय श्रीनित्यानन्देश्वराय मङ्गलम् मङ्गलम् श्रीविद्याम्बायै मङ्गलम् कामदायिन्यै सर्वमङ्गलदात्रे नित्यानन्देश्वर्यै मङ्गलम् मङ्गलम् गुरुदेवाय मोक्षमूलाय मङ्गलम् परमावताराय नित्यानन्दाय गुरवे मङ्गलम् हरि ओम् तत्सत् सर्वम् भगवत् श्रीनित्यानन्द परमशिव पादुकार्पणमस्तु ॐ नित्यानन्दम्।